कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवाश्चैव कुर्वत संजय संजय उवाच दृष्ट्वा तु पाण्डवानीकम् दुर्योधनस्तदा आचार्यमुपसंगम्य वचनं ब्रवीत् वश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च द्रुपदपुत्रेण अग्रशूरा महेश्वासा अर्जुन समायुधि युधानो विराटश्च द्रुपदस्य महारथः काशीराजस्य वीर्यवान् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त तनूजाश्च वीर्यवान् सुभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाये निबोधद्विजोत्तम नायका मम सैन्यस्य ज्ञातं तां ब्रवीमि ते भवान् भीष्मश्च कर्णश्च समितिञ्जयः अश्वत्थामा विकर्णश्च मदस्तिस्तथैव च अन्ये च बहवः शूरा ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदः पर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमे तेषां बलं भीमाभिरक्षितं